श्रीस्वामीसमर्थ आपण ऐकतात् श्रीपाण्डुरङ्ग अष्टकं स्तोत्रं श्रीगणेशाय नमः महा, महायोगपीठे तटेभिमरथ्या वरं पुण्डरीकाय दातुं मुनिन्द्रे समागत्य तिष्ठन्दमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तडीद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं त्विष्टिकाया समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं प्रमाणं भवाब्धिरिदं मामकानं नितम्बकराभ्याधृतो येन तस्मात् विधातुवसत्यै धृतो नाभिकोश परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् स्फुरकौस्तुभभालकृतं कण्ठदेशो श्रिया जुष्टकेयूरकं श्रीनिवासं शिवं शान्तमिड्यं वरं लोकपालं परब्रह्मरूपं भजे पाण्डुरङ्गं शरच्चन्द्रबिपाणनं चारुहासं लसत्कुण्डलक्रान्तगण्डस्थलङ्गं जपारागबिम्बाधरं कच्चनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् किरीटोज्ज्वलवत्सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैर्घर्गं त्रिभङ्गाकृतिबहिरमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् विभुं वेणुनादं चरितं दुरन्दं स्वयं लीलया गोपवेषं दधानं गवां वृद्धकानन्दनन्दं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणीप्राणसञ्जीवनं तं परं धाम कैवल्यमेकं तुरीयम् प्रसन्नं प्रपाप्नीतिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्तवं पाण्डुरङ्गस्य वै पुण्यदं तं पटैत्क्यच्चित्तेन भक्त्या च नित्यं भावाभवो निधितिपीतिर्वात्तकाले हरेरालयं शाश्वन्तम् प्राप्नोति इति श्री पांडुरंगश्च तकमस्तोत्रम् संपूर्णम् शुभं भवतु